ओगुं सुवः ॐ महः ॐ महः ॐ जनः ॐ जनः ॐ तपः ॐ तपः ॐ सत्यम् ओगुं सत्यम् ॐ तत्सवितुर्वरेण्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ओमापः ओमापः ज्योतिरसः ज्योतिरसः अमृतम् ब्रह्म अमृतम् ब्रह्म भूर्भुवस्सुवरो भूर्भुवस्सुवरो मम मम उपात्त दुरितक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् श्रीपरमेश्वरप्रीत्यर्थम् शुभे शुभे शोभने मुहूर्ते श्रीमहाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णागोदावर्योः मध्यदेशे समस्तदेवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमान श्री पार्थिवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे पूर्णिमायाम् बृहस्पतिवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायाम् शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् प्रातः सन्ध्यामुपासिष्ये आपोहिष्ठा मयो भुवः तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसः तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरंग मामवः यस्य क्षयाय जिन्वथ आपो जनयथाचनः सूर्यश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्र्या पापमकारुषम् मनसा वाचा हस्ताभ्याम् पद्भ्या
पद्भ्या मुदरेण शिष्ण्या मुदरेण शिष्ण्या रात्रिस्तदव रात्रिस्तदव लुम्पतु लुम्पतु यत्किञ्च यत्किञ्च दुहितं मयि दुरितं मयि इदमहम् माममृतयोनौ माममृतयोनौ सूर्ये ज्योतिषि सूर्ये ज्योतिषि जुहोमि स्वाहा जुहोमि स्वाहा आपः पुनन्तु आपः पुनन्तु पृथिवीम् पृथिवीम् पृथिवी पृथिवी पूता पूता पुनातु माम् पुनातु माम् पुनन्तु पुनन्तु ब्रह्मणस्पतिः ब्रह्मणस्पतिः ब्रह्मपूता ब्रह्मपूता पुनातु माम् पुनातु माम् यदुच्छिष्टम् यदुच्छिष्टम् अभोज्यम् अभोज्यम् यद्वा यद्वा दुश्चरितम् दुश्चरितम् मम मम सर्वम् पुनन्तु सर्वम् पुनन्तु मामापो मामापो सताञ्च शताञ्च प्रतिग्रहग्गु स्वाहा प्रतिग्रहग्नु स्वाहा अग्निश्च अग्निश्च मामन्युश्च मामन्युश्च मन्युपतयश्च मन्युपतयश्च मन्युकृतेभ्यः मन्युकृतेभ्यः पापेभ्यो पापेभ्यो रक्षन्ताम् रक्षन्ताम् यदह्ना यदह्ना पापमकारुषम् पापमकारुषम् मनसा वाचा मनसा वाचा हस्ताभ्याम् हस्ताभ्याम् पद्भ्याम् पद्भ्याम् उदरेण उदरेण शिष्ण्या शिष्ण्या अहस्तदव लुम्पतु अहस्तदव लुम्पतु यत्किञ्च यत्किञ्च दुहितम् दुरितम् मयि मयि इदमहम् माममृतयोनौ माममृतयोनौ सत्ये ज्योतिषि सत्ये ज्योतिषि जुहोमि स्वाहा जुहोमि स्वाहा त्रिराचामेत् त्रिराचामेतु द्विः परिमृज्य द्विः परिमृज्य सकृदुपस्पृश्य सकृदुपस्पृश्य यत्सव्यम् पाणिम् यत्सव्यम् पाणिम् पादौ पादौ प्रोक्षति शिरः प्रोक्षति शिरः चक्षुषि चक्षुषि नासिके नासिके श्रोत्रे श्रोत्रे दधिक्रावन्नो दधिक्रावण्णो अकारिषम् अकारिषम् जिष्णोरश्वस्य जिष्णोरश्वस्य वाजिनः वाजिनः सुरभिनो सुरभिनो मुखाकरतु मुखाकरतु प्रण आयुगुंषि प्रण आयुगुंषि तारिषतु तारिषतु आपोहिष्ठा आपोहिष्ठा मयो भुवः मयो भुवः तान ऊर्जे तान ऊर्जे दधातन दधातन महेरणाय महेरणाय चक्षसे चक्षसे यो वः शिवतमो रसः शिवतमो रसः तस्य भाजयते हनः तस्य भाजयते हनः उशतीरिव उशतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जिन्वथ
आपो आपो जनयथाचनः जनयथाचनः हिरण्यवर्णाः हिरण्यवर्णाः शुचयः शुचयः पावकाः पावकाः यासु जातः यासु जातः कश्यपो कश्यपो यास्विन्द्रः यास्विन्द्रः अग्निया अग्नीया गर्भम् गर्भम् दधिरे दधिरे विरूपाः विरूपाः तान आपः तान आपः शग्नस्योना शिग्मस्योना भवन्तु भवन्तु यासागुम् राजा यासागु राजा वरुणो याति वरुणो याति मध्ये सत्यानृते मध्ये सत्यानृते अभपश्यम् अवपश्यन् जनानाम् जनानाम् मधुश्च्युतः मधुश्च्युतः शुचयो याः शुचयो याः पावकाः पावकाः तान आपः तान आपः शग्नस्योना शग्मस्योना भवन्तु भवन्तु यासा अन्धे